Shri Gurubhyo Namaha. Good morning, my dear students. Today, I will teach you Sarvanama Shabdaha. Sarvanama Shabdaha means pronoun Shabdas. Shabdaha means noun, right? Sarvanama Shabdaha means pronoun. You know, in English, we have so many pronouns. I, we, you, they, he, she, it. Likewise, in Sanskrit also, we have Sarvanama Shabdaha. Okay, children? Now I will say, you listen carefully. See here. Akarantaha pumlingaha sarvashabdaha ekavachanam dvivachanam bahuvachanam prathama vibhaktihi sarvaha sarvau sarve sambodhana prathama vibhaktihi he sarva he sarvau he sarve dvitiya vibhaktihi sarvam sarvau sarvane tritiya vibhaktihi सर्वेन सर्वाभ्याम सर्वैः चतुर्थी विभक्तिः सर्वस्मै सर्वाभ्याम सर्वेभ्यः पंचमी विभक्तिः सर्वस्मात् सर्वाभ्याम सर्वेभ्यः षष्ठी विभक्तिः सर्वस्य सर्वयोः सर्वेषां सप्तमी विभक्तिः सर्वस्मिन् सर्वयोः सर्वेषु एवं विश्व इतर इत्यादयः दट मीन्स् लाइक दिस् सर्वशब्दः पुंलिङ्गः यू कैन आल्सो से विश्वशब्दः विश्वः विश्वौ विश्वे लाइक दिस् ओके चिल्ड्रन Now I will teach you Sarvashabdaha Strilingaha. Akarantaha Strilingaha Sarvashabdaha. Why I say Akarantaha? Because the word Sarva ends with the sound A. Sarva. Okay, children, listen. Akarantaha Strilingaha Sarvashabdaha Prathama Vibhaktihi. सर्वा सर्वे सर्वाः संबोधन प्रथमा विभक्तिः हे सर्वे हे सर्वे हे सर्वाः द्वितीया विभक्तिः सर्वां सर्वे सर्वाः तृतीया विभक्तिः सर्वया सर्वाभ्यां सर्वाभिः चतुर्थी विभक्तिः सर्वस्यै सर्वाभ्यां सर्वाभ्यः पंचमी विभक्तिः सर्वस्याः सर्वाभ्यां सर्वाभ्यः षष्ठी विभक्तिः सर्वस्याः सर्वयोः सर्वासां सप्तमी विभक्तिः सर्वस्यां सर्वयोः सर्वासु एवं स्त्रीलिंग विश्व प्रभृतयः दट मीन्स् लाइक स्त्रीलिंग सर्व शब्दः वी कैन आल्सो से विश्व शब्दः हाउ यू सी हियर विश्व विश्वे विश्वाः लाइक दिस ओके चिल्ड्रन सर्व शब्दः नपुंसकलिंगः ओके नपुंसकलिंगः मीन्स् न्यूटर जेंडर ओके सी हियर अकारान्तः नपुंसकलिंगः सर्वशब्दः प्रथमा विभक्तिः सर्वं सर्वे सर्वाणि संबोधन प्रथमा विभक्तिः हे सर्व हे सर्वे हे सर्वाणि द्वितीया विभक्तिः सर्वं सर्वे सर्वाणि Then, from Tritiya Vibhaktihi up to Saptami Vibhakti, it is like the Pullingaha. In Pullinga, we saw that Sarvena Sarvabhyam Sarvaihi, right? Likewise, from Tritiya to Saptami Vibhakti. Okay, children, see here.
डकारांतः पुंलिंगः तत्शब्दः तत्शब्दः. देर आर टू मीनिंग्स फॉर तत्शब्दः, ही, शी एंड दट. ओके चिल्ड्रन, प्रथमा विभक्तिः सः, तौ, ते. द्वितीया विभक्तिः तं, तौ, तान. तृतीया विभक्तिः तेन, ताभ्यां, तैः. चतुर्थी विभक्तिः तस्मै, ताभ्यां, तेभ्यः. पञ्चमी विभक्तिः तस्मात्, ताभ्यां, तेभ्यः. षष्ठी विभक्तिः तस्य, तयोः, तेषां. सप्तमी विभक्तिः तस्मिन्, तयोः, तेषु. दकारान्तः स्त्रीलिङ्गः तच्छब्दः. इन् स्त्रीलिङ्गः द मीनिङ्ग् लिटिल् डिफर्स्. वाट् इस् द मीनिङ्ग्? शी अण्ड् दट्. ओके, प्रथमा विभक्तिः सा, ते, ताः. द्वितीया विभक्तिः तां, ते, ताः. तृतीया विभक्तिः तया, ताभ्यां, ताभिः. चतुर्थी विभक्तिः तस्यै, ताभ्यां, ताभ्यः. पञ्चमी विभक्तिः तस्याः, ताभ्यां, ताभ्यः. षष्ठी विभक्तिः तस्याः, तयोः, तासाम्. सप्तमी विभक्तिः तस्यां, तयोः, तासु. लैक्वैस् इन् नपुंसकलिङ्गः, दकारान्तः नपुंसकलिङ्गः तच्छब्दः. प्रथमा विभक्तिः तत्, ते, तानि. द्वितीया विभक्तिः तत्, ते, तानि. शेषं पुंवत्. दट् मीन्स् रिमैनिङ्ग् शब्दास् फ्रम् तृतीया विभक्तिः टु सप्तमी विभक्तिः, इट् ईस् द सेम् लैक् पुंलिङ्गशब्दः. तेन, ताभ्यां, तैः. तस्मै, ताभ्यां, तेभ्यः. तस्मात्, ताभ्यां, तेभ्यः. तस्य, तयोः, तेषां. तस्मिन्, तयोः, तेषु. ओके चिल्ड्रन्, सी हियर्. सर्वनामशब्दः दकारान्तः पुंलिङ्गः एतत् शब्दः. एतत् शब्दः मीन्स् वाट्? तत् शब्दः अण्ड् एतत् शब्दः आर् द सेम्, बट् द मीनिङ्ग् इस् लिटिल् डिफरेण्ट्. तत् शब्दः मीन्स् ही, शी अण्ड् दट्. एतत् शब्दः मीन्स् ही, शी अण्ड् दिस्. ओके, दिस् बाय्, दट् बाय्, विसेनो. लैक्वैस् सः बालः, एषः बालः. सी हियर्, सी द शब्द. दकारान्तः पुंलिङ्गः एतत् शब्दः. प्रथमा विभक्तिः एषः, एतौ, एते. द्वितीया विभक्तिः एतम्, एनम्, एतौ, एनौ. एतान्, एनान्. तृतीया विभक्तिः एतेन, एनेन. एताभ्याम्, एतैः. चतुर्थी विभक्तिः एतस्मै, एताभ्याम्, एतेभ्यः. पञ्चमी विभक्तिः एतस्मात्, एताभ्याम्, एतेभ्यः. षष्ठी विभक्तिः एतस्य, एतयोः, एनयोः, एतेषां. सप्तमी विभक्तिः एतस्मिन्, एतयोः, एनयोः, एतेषु. देन् स्त्रीलिङ्गशब्दः दकारान्तः स्त्रीलिङ्गः एतत् शब्दः. एषा, एते, एताः. एताम्, एनाम्, एते, एने, एताः, एनाः. एतया, एनया, एताभ्याम्, एताभिः. एतस्यै, एताभ्याम्, एताभ्यः. एतस्याः, एताभ्याम्, एताभ्यः. षष्ठी विभक्तिः एतस्याः, एतयोः, एनयोः, एतासाम्.
सप्तमी विभक्ति येतयोः येतासु नौ येतत् शब्दः नपुंसकलिङ्गः सी हियर चिल्ड्रन येतत् येते येतानि येतत् येनत् येते येने येतानि येनानि देन शेषम पुल्लिंगवत् दैट मीन्स बैलेंस तृतीया टू सप्तमी विभक्ति वी हैज टू फॉलो द सेम रूल लाइक पुंलिंग येतेन येताभ्याम येतैः लाइकवाइज ओके चिल्ड्रन नाउ आई विल टीच यू यत् शब्दः ओके यू वांट टू आस्क सम क्वेश्चंस नो हु आर यू ओके फॉर दैट दिस शब्द विल हेल्प यू सी हियर दकारांतः पुंलिंगः यत् शब्दः द मीनिंग इज हु यः यौ ये यम यौ यान येन याभ्याम यैः यस्मै याभ्याम येभ्यः यस्मात् याभ्याम येभ्यः यस्य ययोः येषां यस्मिन् ययोः येषु नौ यत् शब्दः स्त्रीलिङ्गः हु इज शी यू वांट टू आस्क नो फॉर दिस शब्द विल वेरी मच हेल्पफुल फॉर यू सी हियर दकारांतः स्त्रीलिङ्गः यत् शब्दः या ये याः याम ये याः यया याभ्याम याभिः यस्यै याभ्याम याभ्यः यस्याः याभ्याम याभ्यः यस्याः ययोः यासाम यस्याम ययोः यासु नौ यत् शब्दः नपुंसकलिङ्गः सी हियर दकारान्तः नपुंसकलिङ्गः यत् शब्दः यत् शब्दः नपुंसकलिङ्गः वेर इज द यूसेज वाट इज दिस ओके सी हियर यत् ये यानि यत् ये यानि शेषं पुंवत् दैट मीन्स द रिमेनिंग शब्द ऑफ यत् शब्दः नपुंसकलिङ्गः यू हैव टू फॉलो लाइक पुंलिङ्गः यत् शब्दः येन याभ्यां यैः यस्मै याभ्यां येभ्यः यस्मात् याभ्यां येभ्यः यस्य ययोः येषां यस्मिन् ययोः येषु ओके चिल्ड्रन नेक्स्ट दिस इज वेरी इंपॉर्टेंट शब्द युष्मत् शब्द एंड अस्मत् शब्द सी हियर दकारांतः युष्मत् शब्दः त्रिषु लिंगेषु समान रूपः ओके इन ऑल द जेंडर्स द शब्द विल रिमेन द सेम इट विल नॉट चेंज ओके सी हियर एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः त्वं युवां यूयं द्वितीया विभक्तिः त्वां त्वा युवां वां युष्मान् वहा तृतीया विभक्तिः त्वया युवाभ्यां युष्माभिः चतुर्थी विभक्तिः तुभ्यं ते युवाभ्यां वाम युष्मभ्यं वहा पंचमी विभक्तिः त्वत् युवाभ्यां युष्मत् षष्ठी विभक्तिः तव ते युवयोः वाम युष्माकं वहा सप्तमी विभक्तिः त्वयि युवयोः युष्मासु देन आई विल टीच यू अस्मत् शब्दः सी हियर दकारांतः अस्मत् शब्दः त्रिषु लिंगेषु समान रूपः एकवचनं द्विवचनं बहुवचनं
प्रथमा विभक्ति अहम आवाम वयम द्वितीया विभक्ति माम मा आवाम नौ अस्मान नहा तृतीया विभक्ति मया आवाभ्याम अस्माभिः चतुर्थी विभक्ति मह्यम मे आवाभ्याम नौ अस्मभ्यम नहा पंचमी विभक्ति मत आवाभ्याम अस्मत् षष्ठी विभक्ति मम मे आवयोः नौ अस्माकं नः सप्तमी विभक्ति मयि आवयोः अस्मासु दीस टू शब्दास अच्मत् शब्द एंड युष्म शब्द आर वेरी वेरी इंपॉर्टेंट फॉर स्टैंडर्ड 6 टू 10 चिल्ड्रन ओके नाउ आई विल टीच यू अनदर शब्द दिस शब्द विल वेरी मच यूजफुल फॉर फ्रेम द क्वेश्चंस दिस इज कॉल्ड किम शब्द ओके चिल्ड्रन सी हियर मकारान्तः पुंलिङ्गः किं शब्दः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः कः कौ के द्वितीया विभक्तिः कं कौ कान् तृतीया विभक्तिः केन काभ्यां कैः चतुर्थी विभक्तिः कस्मै काभ्यां केभ्यः पंचमी विभक्ति कस्मात् काभ्यां केभ्यः षष्ठी विभक्ति कस्य कयोः केषां सप्तमी विभक्ति कस्मिन् कयोः केषु नाउ आई विल टीच यू किं शब्दः स्त्रीलिङ्गः सी हियर मकारान्तः स्त्रीलिङ्गः किं शब्दः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः का के काः द्वितीया विभक्तिः काम के काः तृतीया विभक्तिः कया काभ्यां काभिः चतुर्थी विभक्तिः कस्यै काभ्यां काभ्यः पंचमी विभक्तिः कस्याः काभ्यां काभ्यः षष्ठी विभक्तिः कस्याः कयोः कासां सप्तमी विभक्तिः कस्यां कयोः कासु नाउ आई विल टीच यू किं शब्दः नपुंसकलिङ्गः ओके चिल्ड्रन सी हियर मकारान्तः नपुंसकलिङ्गः किं शब्दः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः किं के काणि द्वितीया विभक्तिः किं के काणि देन फ्रॉम तृतीया विभक्तिः टू सप्तमी विभक्तिः यू हैव टू से लाइक पुंलिङ्गः केन काभ्यां कैः कस्मै काभ्यां केभ्यः कस्मात् काभ्यां केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु ओके चिल्ड्रन टुडे आई टॉट यू सर्वनाम शब्दः इन सर्वनाम शब्दः वी हैव सम मोर शब्दः दैट आई विल टीच यू टुमारो ओके चिल्ड्रन मीट यू अगेन थैंक यू श्री गुरुभ्यो नमः एबीएस विद्या मंदिर तिरुवल्लूर एबीएस विद्या